नमो भवाय च रुद्राय च नमः षड्भाय च पशुपतये च नमो नीलग्रीवाय च स्थितिकण्ठाय च कपर्धिने च यूयप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय शिवीष्टाय च नमो मेलुष्टमा यचेशमते नमः पार्वतीपतये हर हर महादेव रक्ष मां रक्ष मां। नमो भवाय च रुद्राय च नमः षड्भाय च पशुपतये च नमो नीलग्रीवाय च स्थितिकण्ठाय च कपर्धिने च यूयप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय शिवीष्टाय च नमो मेलुष्टमा यचेशमते नमः पार्वतीपतये हर हर महादेव रक्ष मां रक्ष मां। ఈ అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి।